श्री गणेशाय नमः। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा। धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परम् कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरम् यशास्ता सर्वजीविनां विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापीनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने यमस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा। धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परम् कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरम् यशास्ता सर्वजीविनां विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापीनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने यमस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत्
यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशास्ता सर्वजीविनां। विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशास्ता सर्वजीविनां। विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री
प्रणनाम यमं मुने यमस्ताम शक्ति भजनं कर्मपाकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परम् कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशास्ता सर्वजीविनां विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापीनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम् यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने यमस्ताम शक्ति भजनं कर्मपाकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परम् कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशास्ता सर्वजीविनां विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापीनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्
यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यंस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशास्ता सर्वजीविनां। विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापीनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यंस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशास्ता सर्वजीविनां। विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवनं कर्मफलादः
तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापीनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने। यंस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा। धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशास्ता सर्वजीविनां। विश्वं च कलयत्येव यस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापीनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने। यंस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा। धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशास्ता सर्वजीविनां। विश्वं च कलयत्येव यस्वेषु च सन्ततम्
अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने। यंस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन्निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यस्वेषु च सन्ततम्। अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवनं कर्मफलादः तं यं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने। यंस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापप्रमुच्यते। महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन्निश्चितम्। इति श्री यम अष्टकं सम्पूर्णम्।